अथ तृतीयः सर्गः काव्यसङ्क्षेपः। श्रुत्वा वस्तु समग्रं तद्धर्मात्मा धर्मसंहितं यक्तमन्वेषते भूयो यद्धृतं तस्य धीमतः उपस्पृश्योदकं सम्यक् मुनिः स्थित्वा कृताञ्जलिः प्राचीनाग्रेषु दर्भेषु धर्मेणावेक्षते गतिं रामलक्ष्मणसीताभिराज्ञा दशरथेन च सभार्येण स रामेण यत्प्राप्तं तत्र तत्त्वतः हसितं भासितं चैव गतिर्यायच्छचेष्टितं तत्सर्वं धर्मवीर्येण यथावत् सम्प्रपश्यति स्त्रीतृतीयेन च तथा यत्प्राप्तं चरतावने सत्यसन्धेन रामेण तत्सर्वं चान्ववेक्षितं ततः पश्यति धर्मात्मा तत्सर्वं योगमास्थितः पुरा यत्तत्र निर्वृत्तं प्राणावामलकं यथा तत्सर्वं तत्त्वतो दृष्ट्वा धर्मेण समहाद्युतिः अभिरामस्य रामस्याचरितं कर्तुमुद्यतः कामार्थागुणसंयुक्तं धर्मार्थागुणविस्तरं समुद्रमिव रत्नाढ्यं सर्वश्रुतिमनोहरं स यथा कथितं पूर्वं नारदेन महर्षिणा रघुवंशस्य चरितं चकारा भगवान् ऋषिः जन्म रामस्य सुमहद्वीर्यं सर्वानुकूलतां लोकस्य प्रियतां क्षान्तिं सौम्यतां सत्यशीलताम् नानाचित्रा कथाश्चान्या विश्वामित्रसमागमे जनक्याश्च विवाहं च धनुषश्च विभेदनं रामविवादं च गुणान्देश दशरथेनस्तथा तथा रामाभिषेकं च कैकेय्या दुष्टभावतां विघातं चाभिषेकस्य रामस्य च विवासनं राज्ञः शोकं विलापं च परलोकस्य च श्रयं प्रकृतीनां विषादं च प्रकृतीनां विसर्जनं निषादाधीपसंवादं सोतोपावर्तनं तथा गङ्गायाश्चापि सन्तारं भरद्वाजस्य दर्शनं भरद्वाजाभ्यनुज्ञाना चित्रकूटस्य दर्शनं वास्तुकर्मविवेशं च भरतागमनं तथा प्रसादनं च रामस्य पितुश्च सलिलक्रियां पादुकाग्र्याभिषेकं च नन्दिग्रामनिवासिनं दण्डकारण्यगमनं विराधस्य वधं तथा दर्शनं शरभङ्गस्य सुतीक्ष्णेन समागमम् अनसूयासहास्यां च अङ्गरागस्य चार्पणं दर्शनं चाप्यगस्त्यस्य धनुषो ग्रहणं तथा शूर्पणख्याश्च संवादं विरूपकरणं तथा वधं खरत्रिशिरसोरुत्थानं रावणस्य च मारीचस्य वधं चैव वैदेह्याहरणं तथा राघवस्य विलापं च गृध्रराजनिबर्हणं कबन्धादर्शनं चैव पम्पायाश्चापि दर्शनं शबरीदर्शनं चैव हनुमद्दर्शनं तथा विलापं चैव पम्पायां राघवस्य महात्मनः ऋष्यमोकस्य गमनं सुग्रीवेण समागमं प्रत्यायोत्पादनं सख्यं वाली सुग्रीवविग्रहं वालिप्रमथनं चैव सुग्रीवाप्रतिपादनं ताराविलापं समयं वर्षारात्रनिवासनं कोपं राघवसिंहस्य बलानामुपसङ्ग्रहं दिशः प्रस्थापनं चैव पृथिव्याश्च निवेदनम् अङ्गुलीयकदानं च वृक्षस्याबिलदर्शनं प्रायोपवेशनं चापि सम्पातैश्चैव दर्शनं पर्वतारोहणं चैव सागरस्य च लङ्घनं समुद्रावचनाच्चैव मैनाकस्यपि दर्शनं राक्षसेतर्जनं चैव छायाग्राहस्य दर्शनं सिंहिकायाश्च निधनं लङ्कामलयदर्शनं रात्रौ लङ्काप्रवेशं च एकस्याथा विचिन्तनम् आपानभूमिगमनं अवरोधस्य दर्शनं रावणस्यापि पुष्पकस्य च दर्शनम् अशोकवनिकायानां सीतायाश्चापि दर्शनम् अभिज्ञानप्रदानं च सीतायाश्चापि भाषणं राक्षसीतर्जनं चैव त्रिजटास्वप्नदर्शनं मणिप्रदानं सीताया वृक्षभङ्गं तथैव च राक्षसीविद्रवं चैव किङ्कराणां निबर्हणम् ग्रहणं वायुसूनोश्च लङ्कादाहाभिगर्जनं
प्रतिप्लवनमेवाथा मधूनां हरणं तथा राघवाश्वासनं चैव मणिनिर्यातनं तथा सङ्गमं च समुद्रेण नलसेतोश्च बन्धनं प्रतारं च समुद्रस्य रात्रौ लङ्कावरोधनं विभीषणेन संसर्गं वधोपायनिवेदनं कुम्भकर्णस्य निधनं मेघनादनिबर्हणं रावणस्य विनाशं च सीतावाप्तिमरे पुरे विभीषणाभिषेकं च पुष्पकस्य निवेदनम् अयोध्यायाश्च गमनं भरतेन समागमं रामाभिषेकाभ्युदयं सर्वसैन्यविसर्जनं स्वराज्यरञ्जनं चैव वैदेह्याश्च विसर्जनम् अनागतं च यत्किञ्चिद् रामस्य वसुधातले तच्छकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः अनागतं च यत्किञ्चिद् रामस्य वसुधातले तच्छकारोत्तरे काव्ये वाल्मीकिर्भगवान् ऋषिः। ओम तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे काव्यसङ्क्षेपो नाम तृतीयः सर्गः अथ चतुर्थः सर्गः अनुक्रमणिका। प्राप्तराज्यस्य रामस्य वाल्मीकिर्भगवान् ऋषिः चकारचरितं कृत्स्नं विचित्रापदवात्मान् 24,000 श्लोकानामुक्तवान् ऋषिः तथा सर्वशतान् 50 काण्डानि तथोत्तरं कृत्वापि तन्महाप्राज्ञः सम्भविष्यं सहोत्तरं चिन्तयामास कोन्मे तत् प्रयुञ्जीयादिति प्रभुः तस्य चिन्तयमानस्य महर्षेर्भावितात्मनः अगृह्णीतां ततः पादौ मुनिवेशौ कुशीलवौ तु धर्मग्नौ राजपुत्रौ यशस्विनौ भ्रातरौ स्वरसम्पन्नौ ददर्शाश्रमवासिनौ सतो मेधाविनौ दृष्ट्वा वेदेषु परिनिष्ठितौ वेदोपबृंहणार्थाय तावग्राहयत प्रभुः काव्यं रामायणं कृत्स्नं सीतायाश्चरितं महत् पौलस्यावधमित्येव चकाराचरितव्रतः पाठ्ये गेये च मधुरं प्रमाणै श्रीभिरन्वितं जातिभिः सप्तभिर्युक्तं तन्त्रीलयसमन्वितं रसै शृङ्गारकरुणाहास्यरौद्रभयानकैः वीरादिभिश्च संयुक्तं काव्यमेतदगायतां तौ तु गान्धर्व तत्त्वज्ञौ मूर्च्छनास्थानकोविदौ भ्रातरौ स्वरसम्पन्ना अश्विनाविव रूपिणौ रूपलक्षणसम्पन्नौ मधुरस्वरभाषिणौ बिम्बादिवोत्थितौ बिम्बौ रामदेहात् तथा परौ तौ राजपुत्रौ कास्नेन धर्ममाख्यानमुत्तमं वाचो विधेयं तत्सर्वं कृत्वा काव्यमनिन्दितौ ऋषीणां च द्विजातीनां साधूनां च समागमे यथोपदेशं तत्त्वज्ञौ जगतस्थौ समाहितौ महात्मानौ महाभागौ सर्वलक्षणलक्षितौ तौ कदाचित् समेतानां ऋषीणां भावितात्मनां मध्ये सभं समीपस्थामिदं काव्यमगायतां तच्छ्रुत्वा मुनयः सर्वे बाष्पपर्याकुलेक्षणाः साधु साध्विति तावूचुः परं विस्मयमागताः ते प्रीतमनसः सर्वे मुनयो धर्मवत्सलाः प्रशशंसुः प्रशस्तव्यौ गायन्तौ तौ कुशीलवौ अहो गीतस्य माधुर्यं श्लोकानां तु विशेषतः चिरनिवृत्तमप्येतत् प्रत्यक्षामिव दर्शितं प्रविश्यातावुभौ सुष्ठु भावं तथा भावमागायतां सहितौ मधुरं रक्तं सम्पन्नौ स्वरसम्पदा एवं प्रशस्यमानौ तौ स्तप्तः श्लाघैर्महर्षिभिः संरक्तातरमत्यर्थं मधुरं तावगायतां प्रीतिः कश्चिन्मुनिस्ताभ्यामुत्थितं कलशं ददौ प्रसन्नो वल्कलं कश्चित् ददौ ताभ्यां महायशाः अन्यः कृष्णाजिनं प्रादान्मौञ्जीमन्यो महामुनिः कश्चित् कमण्डलं प्रादाद्यग्नसूत्रामथापरः औदुम्बरीं ब्रुसीमन्यो जपमालामथापरः ब्रुसीमन्यस्तदा प्रादात् कौपीनामपरो मुनिः ताभ्यां ददौ तदा हृष्टः कुठारामपरो मुनिः काषायामपरो वस्त्रं चीरमन्यो ददौ मुनिः जटां बन्धनमन्यस्तु काष्ठरज्जुं मुदान्वितः
यज्ञभाण्डां ऋषिः कश्चित् काष्ठाभारं तथा परः आयुष्यमपरे प्राहुर्मुदा तत्र प्रहर्षयः दुदुश्चैवावरान् सर्वे मुनयः सत्यवादिनः आश्चर्यमिदमाख्यानं मुनिना सम्प्रकीर्तितं परं कवीनामाधारं समाप्तं च यथाक्रमम् अभिगीतमिदं गीतं सर्वगीतेषु कोविदौ आयुष्यं पुष्टिजननं सर्वश्रुतिमनोहरं प्रशस्यमानौ सर्वत्र कदाचित् तत्र गायकौ रथ्यासो राजमार्गेषु ददर्शा भरताग्रजः चानीय ततो भ्रातरौ च कुशीलवौ पूजयामास पूजार्हौ रामः शत्रुनिबर्हणः आसीनः काञ्चने दिव्ये स च सिंहासने प्रभुः उपोपविष्टः सचिवैः भ्रातृभिश्च परन्तपः दृष्ट्वा तो रूपसम्पन्नौ तावुभौ नियतस्तदा उवाचा लक्ष्मणं रामः शत्रुघ्नं भरतं तथा श्रूयतामिदमाख्यानम् अनयोर्देववर्चसोः विचित्रार्थापदं सम्यक् गायकौ समचोदयात् तौ चापि मधुरं व्यक्तं च सचिन्तायत निःस्वनं तन्त्रीलयवदर्थ्यर्थं विश्रुतार्थमुपागायतम् आह्लादयत् सर्वगात्राणि मनांसि हृदयानि च श्रोत्राश्रय सुखं गेयं तद्भौ जनसंसदि इमौ मुनि पार्थिवलक्ष्मणान्वितौ कुशीलवौ चैव महातपस्विनौ ममापि तद्भूतिकरं प्रचक्षते महानुभावं चरितं निबोधत ततस्तु तौ रामवचः प्रचोदितावगायतां मार्गविधानसम्पदा स चापि रामः परिषद्गतः शनैः बभूषयासक्तमना बभूवः ततस्तु तौ रामवचः प्रचोदितावगायतां मार्गविधानसम्पदा स चापि रामः परिषद्गतः शनैर्बभूषयासक्तमना बभूवः। तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकां संहितायां बालकाण्डे अनुक्रमणिका नाम चतुर्थः सर्गः। अथ पञ्चमः सर्गः अयोध्यावर्णन। सर्वा पूर्वमिमं येषामासीत् कृत्स्नवसुन्धरा प्रजापतिमुपादाय नृपाणां जयशालिनां येषां सा सगरो नामा सागरो येन खानितः षष्टिपुत्रसहस्राणि यां यान्तं पर्यवारयन् इक्ष्वाकूणामिदं तेषां राज्ञां वंशे महात्मनां महदुत्पन्नमाख्यानं रामायणमिति श्रुतं तदिदं वर्तयिष्यामि सर्वं निखिलमादितः धर्मकामार्थसहितं श्रोतव्यामनुसूयया कोसलो नाम मुदितः स्फीतो जनपदो महान् निविष्टः सरयूतीरे प्रभूता धनधान्यवान् अयोध्या नाम नगरी तत्रासील्लोकविश्रुता मनुनामानवेन्द्रेण या पुरी निर्मिता स्वयं आयता 10 च 2 च योजनानि महापुरी श्रीमती 3 विस्तीर्णा सुविभक्तमहापथा राजमार्गेण महता सुविभक्तेन शोभिता मुक्तपुष्पवकीर्णेन जलसिक्तेन नित्यशः तां तु राजा दशरथो महाराष्ट्रविवर्धनः पुरीमावासयामासा दिवं देवपतिर्यथा कवाटातोरणवतीं सुविभक्तान्तरापणान् सर्वायन्त्रायुधवतीमौषितां सर्वशिल्पिभिः सूतमागधसंबाधां श्रीमतीमतुलप्रभाम् उच्छाट्टालाध्वजवतीं रत्नशतघ्निशतसङ्कुलां वधूनाटकसङ्घैश्च संयुक्ता सर्वतः पुरीम् उद्यानां रवणोपेतां महतीं सालमेखलां दुर्गगम्भीरपरिखां दुर्गमन्येर्दुरासदां वाजीवारणसम्पूर्णां गोभीरुष्ट्रैः खरैस्तथा सामन्ताराजसङ्घैश्च बलिकर्दमभिरावृतां नानादेशनिवासैश्च मणिग्भिरुपशोभिताम्
प्रसादैरत्नविकृतैः पर्वतैरुपशोभितं कूटागारैश्च सम्पूर्णामिन्द्रस्येवामरावतीं चित्रामष्टापदाकारं वरनारीगणैर्युतं सर्वरत्नसमाकीर्णं विमानागृहशोभितं गृहगाढामविच्छिद्रां समभूमिनिवेशितं शालितुण्डलसम्पूर्णां इक्षुकाण्डरसोदकं दुन्दुभिर्मृदङ्गैश्च वीणाभिः प्रणवैस्तथा नादिताम्रशतमत्यर्थं पृथिव्यां तामनुत्तमां विमानामिव सिद्धानां तपसाधिगतं दिवि सुनिवेशितवेश्मान्तां नरोत्तमसमावृतां ये च बाणैर्न विध्यन्ति विविक्तामपरावरं शब्दवेद्यं च विततं लघुहस्ता विशारदाः सिंहाव्याघ्रवराहाणां मत्तानां नर्दतां वने हन्तारो निशितैर्बाणैः बलाद् बाहुबलैरपि तादृशानां सहस्रैस्तामभिपूर्वं महारथैः पुरीमावासयामासा राजा दशरथस्तदा तामग्निमद्भिर्गुणवद्भिरावृतां द्विजोत्तमैर्वेदषडङ्गपारगैः सहस्रदैः सत्यरथैर्महात्मभिः महर्षिकल्पैरुषिभिश्च केवलैः तामग्निमद्भिर्गुणवद्भिरावृतां द्विजोत्तमैर्वेदषडङ्गपारगैः सहस्रदैः सत्यरथैर्महात्मभिः महर्षिकल्पैरुषिभिः केवलैः ॐ ऋषिभिश्च केवलैः तत्सदिति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे अयोध्यावर्णना नाम 5मः सर्गः अतः 6ठः सर्गः।